चैनल को सब्सक्राइब करें और नए पोस्ट पाने के लिए बेल आइकन दबाएं। मंत्र तंत्र यंत्र चैनल में आप सभी का स्वागत है। आज मैं आप सभी के लिए दुर्लभ प्राचीन विचित्रवीर हनुमान माला मंत्र लेकर आया हूँ। अगर आपके जीवन में बार बार बाधाएं आ रही हैं, अगर भय, नकारात्मक ऊर्जा, शत्रु बाधा या मानसिक तनाव आपको घेर रहा है, तो यह विचित्रवीर हनुमान माला मंत्र आपके लिए एक दिव्य कवच के समान है। कहा जाता है कि यह मंत्र वीर हनुमान जी के उग्र, रक्षक और चमत्कारी स्वरूप को जागृत करता है। इस मंत्र की माला के जाप से डर भागता है, आत्मविश्वास बढ़ता है और जीवन में अदृश्य रक्षा कवच बन जाता है। जो साधक इस मंत्र को श्रद्धा से सुनता है या जपता है, उसके आसपास की नकारात्मक शक्तियां स्वतः ही नष्ट होने लगती हैं। भूत प्रेत बाधा, नजर दोष, शत्रु षड्यंत्र और अनहोनी भय, सब पर यह मंत्र भारी माना गया है। हनुमान जी को विचित्रवीर इसलिए कहा गया है क्योंकि वे हर परिस्थिति में भक्त की रक्षा के लिए अप्रत्याशित और चमत्कारिक रूप से प्रकट होते हैं। यदि यह वीडियो आप तक पहुंची है, तो समझ लीजिए हनुमान जी की कृपा आप पर विशेष रूप से बनी हुई है। इस मंत्र को प्रतिदिन सुबह ब्रह्म मुहूर्त में या मंगलवार या शनिवार को एकाग्र मन से अवश्य सुने। कम से कम 11 बार सुनना अत्यंत लाभकारी और फलदायी माना गया है। मंत्र सुनते समय मन में केवल एक ही भाव रखें, हे विचित्रवीर हनुमान, मेरी रक्षा करो, मुझे शक्ति दो। यह विचित्रवीर हनुमान माला मंत्र मैं आप सभी के लिए 11 बार जाप करके दे रहा हूँ। इसे प्रतिदिन सुने और लाभ लें। चैनल को शेयर करें, सब्सक्राइब करें। इसी गुरुदक्षिणा की हम आपसे आशा करते हैं। धन्यवाद। ओम अस्य श्री विचित्रवीर हनुमन् माला मंत्रस्य श्री रामचंद्रो भगवान ऋषि, अनुष्टुप छंदः, श्री विचित्रवीर हनुमान देवता, ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः। ऋष्यान्दिन्यास। श्री रामचंद्रो भगवान ऋषिये नमः शिरसि, अनुष्टुप छंदसे नमः मुखे, श्री विचित्रवीर हनुमान देवताये नमः हृदये, ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः नमः सर्वांगे। षडन्यास। ॐ रां अंगुष्ठाभ्यां नमः, ॐ ह्रीं तर्जन्याभ्यां नमः, ॐ हुं मध्यमाभ्यां नमः, ॐ ह्रीं अनामिकाभ्यां नमः, ॐ रों कनिष्ठकाभ्यां नमः, ॐ हं करतलकरपुष्टाभ्यां नमः। ध्यानं। वामे करे वैरवहं वहन्तं शैलं परे शृङ्खलामाल्याढ्यं दधानमाध्यमात् मृगवर्णं भजे ज्वलन्तकुण्डलमाञ्जनेयम्। माला मंत्रस्य। ॐ नमो भगवते विचित्रवीर हनुमते प्रलय कालानल प्रभा ज्वलंत प्रताप वज्रदेहाय अंजनी गर्भसंभूताय प्रकट विक्रम वीर दैत्य दानव यक्ष राक्षस ग्रह बंधनाय भूतग्रह प्रेतग्रह पिशाचग्रह शाकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्म राक्षस ग्रह चोर ग्रह बंधनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदयं प्रवेशय प्रवेशय स्फुट स्फुट प्रस्फुट प्रस्फुट सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लङ्काप्रासादभञ्जक सर्वजनं मे वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षणाय कर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचंद्राज्ञा प्रज्ञया मम कार्यसिद्धिं कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ रां ह्रीं रों ह्रैं रों ह्रं फट् श्री विचित्रवीर हनुमते मम सर्वशत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। ॐ अस्य श्री विचित्रवीर हनुमन् माला मंत्रस्य श्री रामचंद्रो भगवान ऋषि, अनुष्टुप छंदः, श्री विचित्रवीर हनुमान देवता, ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः। ऋष्यान्दिन्यास। श्री रामचंद्रो भगवान ऋषिये नमः शिरसि, अनुष्टुप छंदसे नमः मुखे, श्री विचित्रवीर हनुमान देवताये नमः हृदये। ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः। नमः सर्वांगे। षडन्यास। ॐ राम अंगुष्ठाभ्यां नमः। ॐ ह्रीं तर्जन्याभ्यां नमः। ॐ हुं मध्यमाभ्यां नमः। ॐ ह्रीं अनामिकाभ्यां नमः। ॐ रों कनिष्ठकाभ्यां नमः। ॐ हं करतलकरपुष्टाभ्यां नमः। ध्यानं। वामे करे वैरवहं वहन्तं शैलं परे शृङ्खलामाल्याढ्यं दधानमाध्यमात् मृगवर्णं भजे ज्वलन्तकुण्डलमाञ्जनेयम्। माला मंत्रस्य। ॐ नमो भगवते विचित्रवीर हनुमते प्रलय कालानल प्रभा ज्वलंत प्रताप वज्रदेहाय अंजनी गर्भसंभूताय प्रकट विक्रमवीर दैत्य दानव यक्ष राक्षस ग्रह बंधनाय भूतग्रह प्रेतग्रह पिशाचग्रह शाकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्म राक्षस ग्रह चोर ग्रह बंधनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदयं प्रवेशय प्रवेशय स्फुट स्फुट प्रस्फुट प्रस्फुट सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लंका प्रासाद भंजक सर्वजनं मे वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षणाय कर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचंद्राज्ञा प्रज्ञया मम कार्यसिद्धिं कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ रां ह्रीं रों ह्रैं रों ह्रं फट् श्री विचित्रवीर हनुमते मम सर्वशत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। ॐ अस्य श्री विचित्रवीर हनुमन्माला मंत्रस्य श्रीरामचंद्रो भगवान् ऋषि अनुष्टुपछन्दः श्री विचित्रवीर हनुमान देवता ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः। ऋष्यांदिन्यास। श्रीरामचंद्रो भगवान् ऋषिये नमः शिरसि अनुष्टुपछन्दसे नमः मुखे श्री विचित्रवीर हनुमान देवताये नमः हृदये ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः। नमः सर्वांगे। षडन्यास। ॐ राम अंगुष्ठाभ्यां नमः। ॐ ह्रीं तर्जन्याभ्यां नमः। ॐ हुं मध्यमाभ्यां नमः। ॐ ह्रीं अनामिकाभ्यां नमः। ॐ रों कनिष्ठकाभ्यां नमः। ॐ हं करतलकरपुष्टाभ्यां नमः। ध्यानं। वामे करे वैरवहं वहन्तं शैलं परे शृङ्खलामाल्याढ्यं दधानमाध्यमात् मृगवर्णं भजे ज्वलन्तकुण्डलमाञ्जनेयम्। माला मंत्रस्य। ॐ नमो भगवते विचित्रवीर हनुमते प्रलय कालानल प्रभा ज्वलंत प्रताप वज्रदेहाय अंजनी गर्भसंभूताय प्रकट विक्रमवीर दैत्य दानव यक्ष राक्षस ग्रह बंधनाय भूतग्रह प्रेतग्रह पिशाचग्रह शाकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्म राक्षस ग्रह चोर ग्रह बंधनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदयं प्रवेशय प्रवेशय स्फुट स्फुट प्रस्फुट प्रस्फुट सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लंका प्रासाद भंजक सर्वजनं मे वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षणाय कर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचंद्राज्ञा प्रज्ञया मम कार्यसिद्धिं कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ रां ह्रीं रों ह्रैं रों ह्रं फट् श्री विचित्रवीर हनुमते मम सर्वशत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। ॐ अस्य श्री विचित्रवीर हनुमन्माला मंत्रस्य श्रीरामचंद्रो भगवान् ऋषि अनुष्टुपछन्दः श्री विचित्रवीर हनुमान देवता ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः। ऋष्यांदिन्यास। श्रीरामचंद्रो भगवान् ऋषिये नमः शिरसि अनुष्टुपछन्दसे नमः मुखे। श्री विचित्रवीर हनुमान देवताये नमः हृदये। ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः नमः सर्वांगे। षडन्यास। ॐ राम अंगुष्ठाभ्यां नमः। ॐ ह्रीं तर्जन्याभ्यां नमः। ॐ हुं मध्यमाभ्यां नमः। ॐ ह्रीं अनामिकाभ्यां नमः। ॐ रों कनिष्ठकाभ्यां नमः। ॐ हं करतलगर्भुष्टाभ्यां नमः। ध्यानं। वामे करे वैरवहं वहन्तं शैलं परे शृङ्खलामाल्याढ्यं दधानमाध्यमात् मृगवर्णं भजे ज्वलन्तकुण्डलमाञ्जनेयम्। माला मंत्रस्य ॐ नमो भगवते विचित्रवीर हनुमते प्रलय कालानल प्रभा ज्वलंत प्रताप वज्रदेहाय अंजनी गर्भसंभूताय प्रकट विक्रमवीर दैत्य दानव यक्ष राक्षस ग्रह बंधनाय भूतग्रह प्रेतग्रह पिशाचग्रह शाकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्म राक्षस ग्रह चोर ग्रह बंधनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदयं प्रवेशय प्रवेशय स्फुट स्फुट प्रस्फुट प्रस्फुट सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लंका प्रासाद भंजक सर्वजनं मे वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षणाय कर्षय शत्रून् मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचंद्राज्ञा प्रज्ञया मम कार्यसिद्धिं कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ रां ह्रीं रों ह्रैं रों ह्रं फट् श्री विचित्रवीर हनुमते मम सर्वशत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। ॐ अस्य श्री विचित्रवीर हनुमन्माला मंत्रस्य श्री रामचंद्रो भगवान ऋषि अनुष्टुपछन्दः श्री विचित्रवीर हनुमान देवता ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः। ऋष्यांदिन्यास। श्री रामचंद्रो भगवान ऋषिये नमः शिरसि अनुष्टुपछन्दसे नमः मुखे श्री विचित्रवीर हनुमान देवताये नमः हृदये। ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः नमः सर्वांगे। षडन्यास। ॐ राम अंगुष्ठाभ्यां नमः। ॐ ह्रीं तर्जन्याभ्यां नमः। ॐ हुं मध्यमाभ्यां नमः। ॐ ह्रीं अनामिकाभ्यां नमः। ॐ रों कनिष्ठकाभ्यां नमः। ॐ हं करतलगर्भुष्टाभ्यां नमः। ध्यानं। वामे करे वैरवहं वहन्तं शैलं परे शृङ्खलामाल्याढ्यं दधानमाध्यमात् मृगवर्णं भजे ज्वलन्तकुण्डलमाञ्जनेयम्। माला मंत्रस्य ॐ नमो भगवते विचित्रवीर हनुमते प्रलय कालानल प्रभा ज्वलंत प्रताप वज्रदेहाय अंजनी गर्भसंभूताय प्रकट विक्रमवीर दैत्य दानव यक्ष राक्षस ग्रह बंधनाय भूतग्रह प्रेतग्रह पिशाचग्रह शाकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्म राक्षस ग्रह चोर ग्रह बंधनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदयं प्रवेशय प्रवेशय स्फुट स्फुट प्रस्फुट प्रस्फुट सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लंका प्रासाद भंजक सर्वजनं मे वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षणाय कर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचंद्राज्ञा प्रज्ञया मम कार्यसिद्धिं कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ रां ह्रीं रों ह्रैं रों ह्रं फट् श्री विचित्रवीर हनुमते मम सर्वशत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। ॐ अस्य श्री विचित्रवीर हनुमन्माला मंत्रस्य श्री रामचंद्रो भगवान ऋषि अनुष्टुपछन्दः श्री विचित्रवीर हनुमान देवता ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः। ऋष्यांदिन्यास। श्री रामचंद्रो भगवान ऋषिये नमः शिरसि। अनुष्टुप छंदसे नमः मुखे। श्री विचित्रवीर हनुमान देवताये नमः हृदये। ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः नमः सर्वांगे। षडन्यास। ॐ राम अंगुष्ठाभ्यां नमः। ॐ ह्रीं तर्जन्याभ्यां नमः। ॐ हुं मध्यमाभ्यां नमः। ॐ ह्रीं अनामिकाभ्यां नमः। ॐ रों कनिष्ठकाभ्यां नमः। ॐ हं करतलगर्भुष्टाभ्यां नमः। ध्यानं। वामे करे वैरवहं वहन्तं शैलं परे शृङ्खलामाल्याढ्यं दधानमाध्यमात् मृगवर्णं भजे ज्वलन्तकुण्डलमाञ्जनेयम्। माला मंत्रस्य ॐ नमो भगवते विचित्रवीर हनुमते प्रलय कालानल प्रभा ज्वलंत प्रताप वज्रदेहाय अंजनी गर्भसंभूताय प्रकट विक्रमवीर दैत्य दानव यक्ष राक्षस ग्रह बंधनाय भूतग्रह प्रेतग्रह पिशाचग्रह शाकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्म राक्षस ग्रह चोर ग्रह बंधनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदयं प्रवेशय प्रवेशय स्फुट स्फुट प्रस्फुट प्रस्फुट सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लंका प्रासाद भंजक सर्वजनं मे वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षणाय कर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचंद्राज्ञा प्रज्ञया मम कार्यसिद्धिं कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रं फट् श्री विचित्रवीर हनुमते मम सर्वशत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। ॐ अस्य श्री विचित्रवीर हनुमन्माला मंत्रस्य श्रीरामचंद्रो भगवान् ऋषि अनुष्टुपछन्दः श्री विचित्रवीर हनुमान देवता ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः। ऋष्यांदिन्यास। श्रीरामचंद्रो भगवान् ऋषिये नमः शिरसि। अनुष्टुपछन्दसे नमः मुखे। श्री विचित्रवीर हनुमान देवताये नमः हृदये। ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः नमः सर्वांगे। षडन्यास। ॐ राम अंगुष्ठाभ्यां नमः। ॐ ह्रीं तर्जन्याभ्यां नमः। ॐ हुं मध्यमाभ्यां नमः। ॐ ह्रीं अनामिकाभ्यां नमः। ॐ रों कनिष्ठकाभ्यां नमः। ॐ हं करतलगर्भुष्टाभ्यां नमः। ध्यानं। वामे करे वैरवहं वहन्तं शैलं परे शृङ्खलामाल्याढ्यं दधानमाध्यमात् मृगवर्णं भजे ज्वलन्तकुण्डलमाञ्जनेयम्। माला मंत्रस्य ॐ नमो भगवते विचित्रवीर हनुमते प्रलय कालानल प्रभा ज्वलंत प्रताप वज्रदेहाय अंजनी गर्भसंभूताय प्रकट विक्रमवीर दैत्य दानव यक्ष राक्षस ग्रह बंधनाय भूतग्रह प्रेतग्रह पिशाचग्रह शाकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्म राक्षस ग्रह चोर ग्रह बंधनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदयं प्रवेशय प्रवेशय स्फुट स्फुट प्रस्फुट प्रस्फुट सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लंका प्रासाद भंजक सर्वजनं मे वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षणाय कर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचंद्राज्ञा प्रज्ञया मम कार्यसिद्धिं कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रं फट् श्री विचित्रवीर हनुमते मम सर्वशत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। ॐ अस्य श्री विचित्रवीर हनुमन्माला मंत्रस्य श्रीरामचंद्रो भगवान् ऋषि अनुष्टुपछन्दः श्री विचित्रवीर हनुमान देवता ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः। ऋष्यांदिन्यास। श्री रामचंद्रो भगवान ऋषिये नमः शिरसि, अनुष्टुप छंदसे नमः मुखे, श्री विचित्रवीर हनुमान देवताये नमः हृदये, ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः नमः सर्वांगे। षडन्यास। ॐ राम अंगुष्ठाभ्यां नमः, ॐ ह्रीं तर्जन्याभ्यां नमः, ॐ हुं मध्यमाभ्यां नमः, ॐ ह्रीं अनामिकाभ्यां नमः, ॐ रों कनिष्ठकाभ्यां नमः, ॐ हं करतलकरपुष्टाभ्यां नमः। ध्यानं। वामे करे वैरवहं वहन्तं शैलं परे शृङ्खलामाल्याढ्यं दधानमाध्यमात् मृगवर्णं भजे ज्वलन्तकुण्डलमाञ्जनेयम्। माला मंत्रस्य। ॐ नमो भगवते विचित्रवीर हनुमते प्रलय कालानल प्रभा ज्वलंत प्रताप वज्रदेहाय अंजनी गर्भसंभूताय प्रकट विक्रमवीर दैत्य दानव यक्ष राक्षस ग्रह बंधनाय भूतग्रह प्रेतग्रह पिशाचग्रह शाकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्म राक्षस ग्रह चोर ग्रह बंधनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदयं प्रवेशय प्रवेशय स्फुट स्फुट प्रस्फुट प्रस्फुट सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लंका प्रासाद भंजक सर्वजनं मे वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षणाय कर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचंद्राज्ञा प्रज्ञया मम कार्यसिद्धिं कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रं फट् श्री विचित्रवीर हनुमते मम सर्वशत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। ॐ अस्य श्री विचित्रवीर हनुमन्माला मंत्रस्य श्री रामचंद्रो भगवान ऋषि अनुष्टुपछन्दः श्री विचित्रवीर हनुमान देवता ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः। ऋष्यांदिन्यास। श्री रामचंद्रो भगवान ऋषिये नमः शिरसि, अनुष्टुपछन्दसे नमः मुखे, श्री विचित्रवीर हनुमान देवताये नमः हृदये, ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः नमः सर्वांगे। षडन्यास। ॐ राम अंगुष्ठाभ्यां नमः, ॐ ह्रीं तर्जन्याभ्यां नमः, ॐ हुं मध्यमाभ्यां नमः, ॐ ह्रीं अनामिकाभ्यां नमः, ॐ रों कनिष्ठकाभ्यां नमः, ॐ हं करतलकरपुष्टाभ्यां नमः। ध्यानं। वामे करे वैरवहं वहन्तं शैलं परे शृङ्खलामाल्याढ्यं दधानमाध्यमात् मृगवर्णं भजे ज्वलन्तकुण्डलमाञ्जनेयम्। माला मंत्रस्य। ॐ नमो भगवते विचित्रवीर हनुमते प्रलय कालानल प्रभा ज्वलंत प्रताप वज्रदेहाय अंजनी गर्भसंभूताय प्रकट विक्रमवीर दैत्य दानव यक्ष राक्षस ग्रह बंधनाय भूतग्रह प्रेतग्रह पिशाचग्रह शाकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्म राक्षस ग्रह चोर ग्रह बंधनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदयं प्रवेशय प्रवेशय स्फुट स्फुट प्रस्फुट प्रस्फुट सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लंका प्रासाद भंजक सर्वजनं मे वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षणाय कर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचंद्राज्ञा प्रज्ञया मम कार्यसिद्धिं कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रं फट् श्री विचित्रवीर हनुमते मम सर्वशत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। ॐ अस्य श्री विचित्रवीर हनुमन्माला मंत्रस्य श्री रामचंद्रो भगवान ऋषि अनुष्टुपछन्दः श्री विचित्रवीर हनुमान देवता ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः। ऋष्यांदी न्यास। श्री रामचंद्रो भगवान ऋषिये नमः शिरसि, अनुष्टुप छंदसे नमः मुखे, श्री विचित्रवीर हनुमान देवताये नमः हृदये, ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः नमः सर्वांगे। षडन्यास। ॐ राम अंगुष्ठाभ्यां नमः, ॐ ह्रीं तर्जन्याभ्यां नमः, ॐ हुं मध्यमाभ्यां नमः, ॐ ह्रीं अनामिकाभ्यां नमः, ॐ रों कनिष्ठकाभ्यां नमः, ॐ हं करतलकरपुष्टाभ्यां नमः। ध्यानं। वामे करे वैरवहं वहन्तं शैलं परे शृङ्खलामाल्याढ्यं दधानमाध्यमात् मृगवर्णं भजे ज्वलन्तकुण्डलमाञ्जनेयम्। माला मंत्रस्य। ॐ नमो भगवते विचित्रवीर हनुमते प्रलय कालानल प्रभा ज्वलंत प्रताप वज्रदेहाय अंजनी गर्भसंभूताय प्रकट विक्रमवीर दैत्य दानव यक्ष राक्षस ग्रह बंधनाय भूतग्रह प्रेतग्रह पिशाचग्रह शाकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्म राक्षस ग्रह चोर ग्रह बंधनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदयं प्रवेशय प्रवेशय स्फुट स्फुट प्रस्फुट प्रस्फुट सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लंका प्रासाद भंजक सर्वजनं मे वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षणाय कर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचंद्राज्ञा प्रज्ञया मम कार्यसिद्धिं कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ रां ह्रीं रों ह्रैं रों ह्रं फट् श्री विचित्रवीर हनुमते मम सर्वशत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। ॐ अस्य श्री विचित्रवीर हनुमन्माला मंत्रस्य श्रीरामचंद्रो भगवान् ऋषि अनुष्टुपछन्दः श्री विचित्रवीर हनुमान देवता ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः। ऋष्यांदी न्यास। श्री रामचंद्रो भगवान ऋषिये नमः शिरसि, अनुष्टुप छंदसे नमः मुखे, श्री विचित्रवीर हनुमान देवताये नमः हृदये, ममाभीष्ट सिद्ध्यर्थे माला मंत्र जपे विनियोगः नमः सर्वांगे। षडन्यास। ॐ राम अंगुष्ठाभ्यां नमः, ॐ ह्रीं तर्जन्याभ्यां नमः, ॐ हुं मध्यमाभ्यां नमः, ॐ ह्रीं अनामिकाभ्यां नमः, ॐ रों कनिष्ठकाभ्यां नमः, ॐ हं करतलकरपुष्टाभ्यां नमः। ध्यानं। वामे करे वैरवहं वहन्तं शैलं परे शृङ्खलामाल्याढ्यं दधानमाध्यमात् मृगवर्णं भजे ज्वलन्तकुण्डलमाञ्जनेयम्। माला मंत्रस्य। ॐ नमो भगवते विचित्रवीर हनुमते प्रलय कालानल प्रभा ज्वलंत प्रताप वज्रदेहाय अंजनी गर्भसंभूताय प्रकट विक्रमवीर दैत्य दानव यक्ष राक्षस ग्रह बंधनाय भूतग्रह प्रेतग्रह पिशाचग्रह शाकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्म राक्षस ग्रह चोर ग्रह बंधनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदयं प्रवेशय प्रवेशय स्फुट स्फुट प्रस्फुट प्रस्फुट सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लंका प्रासाद भंजक सर्वजनं मे वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षणाय कर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचंद्राज्ञा प्रज्ञया मम कार्यसिद्धिं कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ रां ह्रीं रों ह्रैं रों ह्रं फट् श्री विचित्रवीर हनुमते मम सर्वशत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। चैनल को सब्सक्राइब करें और नए पोस्ट पाने के लिए बेल आइकन दबाएं।